जयतार भैरव हारार महादेव. माझे नाव राणी शिवशारण सुतार. आज मी 18वा शिष्य म्हणणार आहे. हर जे काय बरं, हर हर महादेव. माझं नाव राधिका क्षीरसागर सुतार. मी मी आज अथर्व शीर्ष बोलणार आहे. श्री गणेशाय नमः. श्री गणेशाय नमः. सार्थ. सार्थ. श्री. श्री. गणपती. गणपती. अथर्व शीर्षम. अथर्व शीर्षम. ओम. ओम. भद्रम. भद्रम. कर्णिवाम. तरिणिभम. शृणुयाम. सूर्याम. देवाहम. देवाहम. भद्रम. भद्रम. पशेमाक्ष. पशेमाक्ष. जत्रा. जत्रा. स्त्रीरंगेस्तु. हेरण्यस्तु. सुवास. सुवांस. अनिभू. धनिहु. वेशम. वेशम. देवहितम. देवहितम. यदायु. यदायु. ओम. ओम. स्वस्ति. स्वस्ति. न इंद्रो. न इंद्रो. वृद्धश्रवाः. रुद्रशवाः. स्वस्ति. स्वस्ति. न पूषा. न पुषा. विश्ववेदाः. विश्ववेदाः. स्वस्ति. स्वस्ति. नास्तस्र. नास्वस्व. अरिष्टनेमिः. अरिष्टनेमिः. स्वस्ति. स्वस्ति. नो. नो. बृहस्पतिर्दधातु. बृहस्पतिर्दधातु. ॐ. ओम. शान्ति. शांति. शान्ति. शांति. शान्ति. शांति. ॐ नमस्ते गणपतये. ओम नमस्ते गणपतये. तमेव प्रत्यक्षं तत्त्वमसि. तमेव प्रत्यक्षं तत्त्वमसि. तमेव केवलं कर्तासि. तमेव केवलं धरतासि. तमेव केवलं धर्तासि. त्वमेव केवलं धरतासि. तमेव केवलं हर्तासि. त्वमेव केवलं हरतासि. तमेव सर्वं. त्वमेव सर्वं. कल्पितं ब्रह्मासि. सर्वदं ब्रह्मासि. त्वं. त्वं. साक्षादात्मासि. त्वं साक्षादात्मासि. नित्यं. नित्यं. ऋतं वच्मि. ऋतं वच्मि. सत्यं वच्मि. सत्यं वच्मि. अवत्व माम्. अवत्वं माम्. अवक्तारम्. अवतारम्. अवश्रोतारम्. अश्रोतारम्. अवधातारम्. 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 अवानुचानवं शिष्यम्. अवानुचानवशिष्यम्. अवपश्चातात्. अवपश्चातात्. अवपुरस्तात्. अवपुरस्तात्. अवुत्तरातात्. अवतरातात्. अवदक्षिणातात्. अवदक्षिणातात्. अवचोधारतात्. अवचोद्वार्तात्. अवधारातात्. अवधरान्तात्. सर्वतो मां. सर्वतो मां. पाहि पाहि. पाहि पाहि समन्तात् समन्तात्. तव वाङ्मयस्तव चिन्मयः. तव वाङ्मयस्तव चिन्मया. त्वमानन्दस्मब्रह्ममयाः. त्वम् आनन्दस्ववर्ममया. त्वं सच्चिदानन्दद्योतियोऽसि. त्वं सच्चिदानन्दादितोऽसि. त्वं प्रत्यक्ष ब्रह्मासि. तव प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयो विज्ञानमयोऽसि. त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं तत्त्वो जायते. सर्वं जगदं त्वत्तो जायते. सर्वं जगदिदं तत्त्वस्तिष्ठति. सर्वं जगदं तैरेमे. सर्वं जगदिदं. सर्वं जगदं. तत्त्वस्ति. तत्त्वस्ति. सति. सर्वं जगदिदं. सर्वं जगदं. त्वयि. त्वयि मयि. लयमेष्यति. लयमलयिष्यति. सर्वं जगदिदं. सर्वं जगदं. त्वयि. त्वयि. प्रत्येति. प्रत्येति. त्वं. त्वं. भूमिरापो. भूमिरापो. नलो. नरो निलो निलो. नभः. नभः. त्वं. त्वं. चत्वारि. चत्वारि. वाक्पदानि. वाक्पदानि. त्वं. त्वं. गुणत्रयातीतः. गुणत्रयातीतः. त्वं. वाम अवस्थात्रयातीतः अवस्थादयतीतः त्वं त्वं देहत्र देहत्र यातीतः यातीतः त्वं त्वं कालत्र कालत्र यातीतः यातीतः त्वं त्वं मूलाधार मूलाधार स्थितोऽसि स्थितोऽसि नित्यं नित्यं त्वं त्वं शक्ति शक्ति क्रियात्मकः प्रयात्मकः त्वां त्वं योगिनो योगिनो ध्यायन्ति ध्यायन्ति नित्यं नित्यं त्वं त्वं ब्रह्मा ब्रह्मा त्वं त्वं विष्णुस्त्वं विष्णुस्त्वं रुद्रस्त्वं रुद्रस्त्वं इन्द्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं अग्निस्त्वं वायुस्त्वं वायुस्त्वं सूर्यस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं चन्द्रमास्त्वं ब्रह्मभूर्वः ब्रह्मभूर्वा स्वां स्वाहा गणादि गणादि पूर्वमूर्चाय पूर्वमुच्चार्य वर्णादि वर्णादि तदनन्तरम् तदनन्तरम् अनुस्वारः अनुस्वार परतरः परतरः अर्धेन्दु अर्धेन्दु लसितं लसितं तारेण रुद्धं तारेण रुद्धं तत्त्व तत्त्व मनु मनु स्वरूपं स्वरूपं ककार दकार पूर्वरूपं पूर्वरूपम् अकारो अकारो मध्यम रूपं मध्यमरूपम् अनुस्वाराञ्चन्ति रूपं अनुस्वाराचादिरूपं बिन्दुरुत्तरूपं बिन्दुरूपं नादः नादा सन्धानं सन्धानं सहिता सन्धि सैषा सन्धि सैषा सैषा गणेश विद्या गणेशविद्या गणक ऋषी गणकर्षि चत्र निक्षुरुद्र गायत्री छन्दः गायत्री छन्दः गणपतिर्देवता गणपतिर्देवता ॐ ॐ गण धन गणपतये नमः गणपते नमः एकदन्ताय एकदन्ताय विद्महे विद्महे वक्रतुण्डाय वक्रतुण्डाय धीमहि धीमहि तन्नो तन्नो दन्ती दन्ती प्रचोदयात् प्रचोदयात् एकदन्त एकदन्त चतुर्हस्तं चतुरस्तं पाशं पाशं कुशं धारिणं कुशधारिणं रन्धं च रड्डं च अर्धं च हर्दं च हस्ते हस्तै त्रिभार्ण बिभ्राणं मूषकध्वजं मूषकध्वज रक्तलम्बोदरं रक्तलम्बोदरं कर्पूरकर्णकं सर्पकर्णकं रक्तवाससं रक्तवाससं रक्तगन्धानु रक्तगन्धानुलिप्ताः लिपिङ्गाः लिपिण्डाः रक्तपुष्पैः रक्तपुष्पैः पूजितं सुपूजितं भक्तानुकम्पिन् भक्तानुकम्पिन् देवं देवं जगत्कारणं जगत्कारणं मञ्चुतम् अच्युतम् आविर्भूतत आविर्भूतं सृष्ट्याद्व सुत्याद प्रकृते प्रकृते पुरुषात् परं पुरुषात् परं पुरुषात् परं पुरुषात् परं यवं त्वं यवं यवं ध्यायन्ति ध्यायन्ति यो नित्यं योनितं स योगी योगिनावरः स्वयोगियोगिनवरः नमो रातपतये नमो राटपतये नमो गणपतये नमो गणपतये नमः प्रथम पतये नमो व्रतं पतये नमस्तेस्तु नमस्तेऽस्तु लम्बोदराय लम्बोदराय एकदन्ताय एकदन्ताय विघ्ननाशिने विघ्ननाशिने शिवसुताय शिवसुताय श्रीवरदमूर्तये श्रीवरदमूर्तये नमो नमः। नमो नमः। यथ यथा दतर्वशीर्ष दतर्वशिष्य योदिते योगिते स स ब्रह्मभूयाय ब्रह्मभूयाय गणपते गणपते स स सर्वविघ्नेन। सर्व विघ्न बाधते। बाधते। स सर्वता स सर्वदा सुख सुख मेधते। वेदते। स स पंच महापापात् स पंच महापापा प्रमुच्यते। प्रमुच्यते। सायं धियानो सायं धियानो दिवस्कृन्तः दिवस्कृन्तः पापं पापं नाशयति। नाशयति। प्रातार प्रातार धियानो यानो रात्रिकृन्त रात्री गुंत पाप पाप नाशयन्ति। नाशयन्ति। साय साय प्रातः प्रातः प्रयोजनो प्रयोजनो पापो पापो भवति। भवति। सर्वत्र धियानो सर्वदा धियानो विघ्न भवति। परविघ्नभूति धर्मार्थ धर्मांत काममोक्ष काममोक्ष च वन्दिति। च वन्दिति। दम नम अथर्वशीर्ष अथर्व शीर्ष विशेषाय विशेषाय देयं हृदयं यो यदि यौवति मोहाद्यसिद्धि मोहाद्यशक्ति स पापीयान् भवति। सपापिया भवति। सहस्रावर्तनात् सरस्वावर्तनात् यं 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 कामामधिते कामानमधते तं त्वं गमनेन गमनेन साधयते। साधयते। अनेन अनेन गणपति गणपति मभिषि भविषि चति चति स च वाग्मी वाग्मी भवति। भवति। चतुर्थ्या मनश्नन् चतुर्था मनस्नन् जपति जपति स विद्यावान् च विद्यावान् भवति। भवति। इतर्थवर्णं विदतवर्णं वाक्याहं वाक्याहं ब्रह्मद्यावरन् ब्रह्मद्यावरं विद्यातः विद्यातः न बिभेति न बिभेति कदाचिनेति कदाचिनेति यो रो दुर्वाङ्करेजति जति स वैष्णव पाप भवति। स्वयष्णपाभवति यो लाजयति ओ राजजति स यशोवान् भवति। स योजवान् भवति। स मेधावान् भवति। स मेधावान् भवति। यो मोदक सहस्रयस्ति ते मूढ मोदक सहस्रेण ओ रूढं शरतां यजति यजति स वञ्चित फलं स्वयोचित फलं वञ्चितं पावनोक्ति सारं पावति य साजं सन्तति तं साजसन्तति यं यं साजसमी साजसमी यर्जति प्रियं जति स सर्वं लप्ते तं सर्वं लप्ते स सर्वं लप्ते स सर्वं लप्ते। अष्टो ब्रह्मणान् अष्टो ब्रह्मणां सम्यक् सम्यग् ग्रहायित्वा धायित्वा सूर्यवर्चस्वी भवति। सूर्यवर्षस् भवति। गृहे महानद्या सूर्यमानदा प्रतिमास्मितो वा प्रतिमास निडवा जपत्वा जटत्वा सिद्धमन्त्रो भवति। सिद्धमन्तर्भवति। महाविघ्नात् प्रमुच्यते। महाविघ्नान् प्रमुच्यते। महादोषात् प्रमुच्यते। महादोषान् प्रमुच्यते। महापापात् प्रमुच्यते। महापापान् प्रमुच्यते। स सर्वविवद् भवति। स सर्वे भवति। स सर्वविवद् भवति। स सर्वत् विगतवति। यं वेद यं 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 य यं य यं वेद वेद इतुप ऋतुप निशताः निशताः। ॐ सह नाववतु ॐ सह नावतो सह नौ स नः भुनक्तु गणक्तु सह वीर्य सर्वीर्य कारवावहे कारवावहे। तेजस्विनावति तेजस्वी नमस्तु नमस्तु मा विद्विषावहे। महाविद्विषामहे। ॐ ॐ भद्रां भद्रं कर्णिभा कर्णिभा सूर्या सूर्या देवाहं देवाहं भद्रं भद्रं पश्येमाक्ष पश्येमाक्ष धिय धिय तत्राहं जत्राहं रङ्गेस्तुष्टु श्रेरङ्गेस्तुस्तु वास्तनिगो वास्तनिभू वेषं वेष देवहितं देहवीतं यदायु। यदायु। ॐ ॐ स्वस्ति स्वस्ति इन्द्रो ऐन्द्रो उदश्रवाः पुनश्रवाः किना पुष्या स्वस्तिदा पुरुषा विश्ववेदाः विश्ववेदाः ते स्वस्ति नास्तश्रो राष्ट्रस्व अरिष्टनेमिः अरेभ्यः स्वस्ति स्वस्ति नो नो बृहस्पतिर्दधातु। बृहस्पतिर्दातु। ॐ ॐ ॐ शान्ति शान्ति शान्ति। शान्ति। धन्यवाद। धन्यवाद।